त्वदिच्छया देवी पुलस्त्यवाचा पराशरात् विष्णुपुराणकर्तुः मुनेर्हरिर्लोकहिताय दीपात् यथा प्रदीपो झणि कृष्णनामा वेदं चतुर्धा विदधत्स कृष्ण द्वैपायनो व्यास इति प्रसिद्धः वेदान्तसूत्राणि पुराणजालं महेतिहासं च महांश्चकार तपः प्रवृत्तः कळविङ्खपोतं मात्रा ससं लालितमाश्रमान्ते पश्यन्न धन्या मणपत्यतां स्वां सपुत्रभाग्यातिशयं च दध्यौ सत्पुत्रलाभाय तपश्चिकीर्षु स्तीव्रं महामेरु समीपमेत्य आराधनीयः क इति क्षणं स चिन्तातुरो लोकगुरुः स्थितो अभूत् श्रीनारदस्तत्र समागतस्त्वत् कृपाकटाक्षां कुरवन्महर्षिः अज्ञार्दिसम्पूजित आसनस्थो व्यासेन पृष्टः प्रहसन्निवाह किं चिन्तया कृष्ण भजस्व देवीं कृपावती वाञ्छितदानदक्षा अहेतुरेषा खलु सर्वहेतुर्निरस्तसाम्यातिशया निरीहा सैषा महाशक्तिरिति प्रसिद्धा यदाज्ञया ब्रह्मरमेशरुद्राः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्ति काले न च ते स्वतन्त्राः यस्याश्च ते शक्तिभिरेव सर्व कर्माणि कुर्वन्ति सुरासुराध्याः मर्त्या मृगाः कृष्णपतत्रिणश्च शक्तेर्विधेयाः क इह विधेयः प्रत्यक्षमुख्यैर्न च सा प्रमाणैर्ज्ञेया तपोभिः कठिनैर्व्रतैश्च न वेदशास्त्राध्ययनेन चापि भक्त्यैव जानाति पुमान् महेशीम् तामेव भक्त्या सततं भजस्व सर्वार्थदां कृष्ण तवास्तु भद्रम् इत्यूचुषि ब्रह्मसुते गते स व्यासस्तपोर्थं गिरिमारुरोह इहास्मि पर्याकुलचित्तवृत्तेर्गुरुं न पश्यामि महत्तमं च सन्मार्गतो मां नय विश्वमातः प्रसीद मे त्वां शरणं व्रजामि।